अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि। ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असित्वमुत्तममनाश्रवमरोगणम्। ॐ नीचैखनन्ति सुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत्। ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम्। ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि। ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असित्वमुत्तममनाश्रवमरोगणम्। ॐ नीचैखनन्ति सुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत्। ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम्। ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि। ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असित्वमुत्तममनाश्रवमरोगणम्। ॐ नीचैखनन्ति सुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत्। ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत्। ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम्। ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि। ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असित्वमुत्तममनाश्रवमरोगणम्। ॐ नीचैखनन्ति सुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत्।
ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वः ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तै कृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते
तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वप ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तैकृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वप ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तैकृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वप ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम् ॐ अधो यदवदावत्यवत्कमधिपर्वतात् तत्तैकृणोमि भेषजं सुभेषजं यथाससि ॐ आदङ्गाकुविदङ्गा शतं या भेषजानि ते तेषाम् असि त्वमुत्तममनाश्रवमरोगणम् ॐ नीचैखनन्त्युसुर अरुस्राणमिदं महत् तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ उपजीका उद्भरन्ति समुद्रादधिभेषजं तदास्रावस्य भेषजं तदु रोगमशीशमत् ॐ अरुस्राणमिदं महत् पृथिव्या अध्युद्भृतं तदास्रावस्य भेषजं तदु रोगमनीनशत् ॐ शं नौ भवन्त्वप ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षसाम् आराद्विसृष्टा इषवः पतन्तु रक्षसाम्।